नमस्कारः श्रद्धे नितिन महोदयः, प्राचार्य महोदयः, उपप्रधानाचार्य, प्रधानाचार्य महोदया च शिक्षकगणाः अद्य संस्कृत लघुभाषण प्रतियोगितायां भवतां हार्दिकं स्वागतं कुर्मः। अस्माकं देशस्य प्राचीनतमा भाषा संस्कृत भाषा अस्ति। एषा भाषा सरला भाषा सुगमा च अस्ति। सर्वासां भाषाणां जननी एषा भाषा एव अस्ति। प्रथमं ज्ञानदात्री सरस्वती देव्याः ध्यानाय ओंकारेश कारयामि। अनन्तरम् अहं प्राचार्य महोदयं प्रेरणायै निवेदयामि। अस्माकं प्राचार्य आज बहुत ही खुशी का विषय है कि आप सब लोग संस्कृत की लघु भाषण प्रतियोगिता में भाग लेने के लिए यहाँ पर एकत्रित हुए हैं। जैसा कि आप जानते हैं, संस्कृत जो भाषा है, इसका जो इतिहास है वो बहुत ही गौरवपूर्ण है और हमारे देश में, हमारे भारतवर्ष में संस्कृत जो है इसका बहुत ज्यादा महत्व था। जब राजा महाराजाओं के समय में संस्कृत का महत्व था। जितने भी शास्त्र हैं वो सब शास्त्र संस्कृत में लिखे गए थे और आज भी हमें इस भाषा पे गर्व है। मैं आप लोगों को बधाई देता हूँ कि आप यहाँ पर चुने गए हैं और इस संस्कृत भाषण प्रतियोगिता में अपना योगदान दे रहे हैं। धन्यवाद। अनन्तरम् अहम् उपप्रधानाचार्य महोदया प्रेरणायै निवेदयामि। हमारे लिए आज बहुत गौरव का विषय है कि ये मौका मिला आपको संबोधित करने का और आप इस प्रतियोगिता में भाग ले रहे हैं, आप इसके लिए चुने गए। ये आपके लिए भी बहुत गौरव का विषय है और आशा करते हैं कि इसी तरह आप आगे बढ़ते जाएंगे अपने जीवन में, विभिन्न प्रतियोगिताओं में भाग लेते हुए और हर चुनौती को स्वीकार करते हुए। हमें विश्वास है इस विद्यालय को, आपके टीचर्स को, कि जो भी चुनौती आपके समक्ष आएगी आप उसको पूरी ईमानदारी से उसका सामना करेंगे और उसमें ईमानदारी से भाग लेंगे और उसका नतीजा जो है आपके हित में होगा। जहाँ तक संस्कृत भाषा का ज्ञान है या उसके बारे में अगर कहा जाए तो वो हमारी हर भाषाओं की जननी है। हमारा इतिहास इस बात का गवाह है और अगर बहुत ध्यान से गहराई में जाया जाए तो हमको समझ में आता है कि हर भाषा का जो उदय हुआ है वो इसी भाषा से है। और आपका ये जो एक तरीका है इस भाषा को सम्मान देने का, ये हम लोगों के लिए बहुत ही गौरव की बात है और आप सभी को शुभकामनाएं। आप हर चीज में सफल हों। धन्यवाद। धन्यवादः प्राचार्य महोदयः, उपप्रधानाचार्य महोदया। अस्मिन् लघुभाषणस्य सुअवसरे अहं सर्वप्रथमं कृष्ण अग्रवालं नवम श्रेण्यां भवन्तं समक्षम् आगत्य स्वविचारं प्रकटयामि। सर्वेभ्यः नमस्कारः। मम अभिधानं कृष्ण अग्रवालः अस्ति। अहं कक्षा नवमीयां जी वर्गे दिल्ली पब्लिक स्कूल भोपाल नगरे पठामि। मम विषयः अस्तु भवेत् परिवर्तनम् इति। अस्माकं भारतदेशे प्राचीनकालात् संस्कृते संस्काराणां च तर्कः अस्ति। अत्र ज्ञान विज्ञानादि समग्रांशानाम् अन्विशेषणम् अभवत्। अस्य विलक्षणा तर्कपूर्णा संस्कृतिः चिरकाले स्वमहत्त्वं स्पश्यति। अस्य
समय समय समाजे वैचारिक संस्कृति भाषिकादि परिवर्तनं जायते इत्यस्मिन् परिवर्तने समाजस्य कल्याणं सन्निहितं भवति। सम्प्रति सर्वे जनाः दुःखिना भवन्ति। आतङ्कवादः, भ्रष्टाचारः, दुराचारः, स्त्रीणाम् असुरक्षा अनेकाः समस्याः जनान् पीडयन्ति। सर्वकारः अपि केवलं धनिवर्गीयधीना जाता। कोऽपि स्वकर्तव्यं न पाल्यते। 5 वर्षेषु केवलं घोषणाः श्रूयन्ते। समाजे निर्धनाः, विपन्नाः, सुख समृद्धिहीनाः, दलितवर्गः जनाः त्रस्ताः आकुलाः सन्ति। शिक्षा व्यवस्था सेवायै जाता। धर्म प्रदर्शनाय अभवत्, बलप्रपीडनाय अभवत्। अस्मिन् समाजे परिवर्तनं जायते। परिवर्तनं नायकेषु भवेत्, परिवर्तनं समाजे भवेत्। तदा एव सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत् इत्युक्ति चरितार्थः भविष्यति। अस्माकं देशः विश्वगुरु भविताः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। अधुना अहं पूर्वी जोशी नवमी कक्षायाः अकारयामि। मम नाम पूर्वी जोशी। अहं नवमी कक्षायां H वर्गे दिल्ली पब्लिक स्कूल विद्यालय भोपाल नगरे पठामि। मम विषयः उद्यमेन साफल्यम्। अधुना वयं सर्वे केवलं सुखं वाञ्छामः, किन्तु केवलम् इच्छामात्रेण सुखं न प्राप्यते। सुखार्थम् उद्यमः आवश्यकः। सत्यमेव उक्तम्, उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। यदि वयम् उद्यमेन कुर्मः तर्हि सफलतां प्राप्नुमः। यदि आलस्येन मनुष्यः किमपि न प्राप्नोति। आलस्यं मनुष्यस्य महान् शत्रुः अस्ति। छात्राः अभ्यासेन उद्यमेन परीक्षायाम् उत्तीर्णाः भवन्ति। यः आलस्यं कृत्वा स्वपिति पाठं न स्मरति अथवा अभ्यासं न करोति, तर्हि सः अनुत्तीर्णः भवति। अतः कथयति, अलस्य कुतो विद्या, अविद्यस्य कुतो धनम्, अधनस्य कुतो मित्रम्, अमित्रस्य कुतो धनं, कुतो सुखम्। संक्षेपेण कथयति यत् आलस्यस्य विद्या नास्ति, धनं नास्ति, मित्रं नास्ति, न च सुखम् अस्ति। केचन कथयन्ति न ईश्वरः यस्य सहायं न करोतु तर्हि सफलः भवति। परन्तु एवं नास्ति बन्धो। उद्यमः, साहसं, धैर्यं, शक्तिबुद्धिपराक्रमः षडेते यत्र वर्तन्ते तत्र देवः सहायकृतः। मित्राणि, देवः अपि उद्योगिनः पुरुषस्य सहायतां करोति। मनसा वाचा कर्मणा यः सम्यक् तया परिश्रमं कुर्वन्ति, निश्चयेन सः सफलः भवति। अस्मिन् संसारे निसर्गेण दत्ताः बहुविधाः पदार्थाः सन्ति, किन्तु मानवाः यदि परिश्रमं न कुर्वन्ति तर्हि कः तेषाम् उपयोगः। सर्वसमर्थवान् पुरुषः अपि परिश्रमेण विना मृतः इव। अतः अस्माभिः सर्वदैव उद्योगाय आचरणीयम्, यतोहि उद्योगिनः पुरुष सिंहमुपैति लक्ष्मीः इति उक्त्वा अहं मम विचारान् विरमामि। जयतु संस्कृतं, जयतु भारतम्। अधुना अहं तन्वी काम्बले नवमश्रेण्यां भवन्तं समक्षम् आगत्य स्वविचारं प्राकटयामि। नमस्कारः, मम नाम तन्वी काम्बले अस्ति। अहं नवमी कक्षायां जी वर्गे दिल्ली पब्लिक स्कूल भोपाल इति विद्यालये पठामि। मम विषयः पर्यावरणस्य प्रदूषणम् अस्ति। अस्माकं स्वतन्त्रभारते अद्यापि जनाः पर्यावरणं प्रति सचेताः न अस्ति। तयैव दिशा एषः अल्पीयान् प्रयत्नः। अस्माकं जीवने
प्रतिदिनं पर्यावरणप्रदूषणं वर्धते। मलिनः वायुः, मलिनं जलं च सर्वत्र सन्ति। प्रदूषणात् जनाः रुग्णाः भवन्ति, पशवः वृक्षाः च रुग्णाः भवन्ति। प्रदूषणं विकरालं रूपम् अहं गङ्गायां नद्यां विस्तृतम् उदाहरणेन वदामि। भारते नदीषु गङ्गा एव प्रमुखा। गङ्गा हिमालयात् प्रभवति सागरं प्रति वहति च। मार्गे अन्याः नद्यः तस्याः प्रवाहे मिलन्ति। धार्मिकाः जनाः गङ्गा पवित्रा मान्यते। अतः जनाः गङ्गायां जलं प्रविशन्ति, स्नानं कुर्वन्ति च। अपि तु जनाः इतः ततः पूजायां सामग्री क्षिपन्ति। एतत् कारणेन गङ्गा दूषिताः भवन्ति। तत्र साधवः मुखमार्जनं कुर्वन्ति, अनन्तरं ते अपि गङ्गायां स्नानं कुर्वन्ति। कोऽपि क्षेत्रं न आरक्षितम्, अतः जनाः सर्वत्र सञ्चरन्ति। एतत् कारणेन गङ्गा दुःखिता। यथा एकेन हस्तेन तालिका न सम्प्रपद्यते, तथा उदयं परित्यक्तं पर्यावरणं न सुरक्षितं भवति। निश्चय शोकुलकर 10वीं कक्षायाम् अकारयामि। सुप्रभात। मम नाम निश्चय शोकुल। अहं 10वीं कक्षायां छात्रः अस्मि। अहं दिल्ली पब्लिक स्कूल विद्यालय भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिः अस्ति। भारतस्य गरिमा अत्र वेशभूषा, भारतस्य गरिमा अत्र खाद्यपदार्थः, भारतस्य गरिमा ज्ञान विज्ञान योग ध्यान, भारतस्य गरिमा वृद्धजनानाम् अभिवादनं, पशूनाम् आदरः, भारतस्य गरिमा विश्वे जगद्गुरोः स्थाने अस्ति। भारतस्य गरिमा अत्र विविधता, भारतस्य गरिमा अत्र विविधतायाम् एकता अस्ति। भारतस्य गरिमा वसुधैव कुटुम्बकमस्य भावः अस्ति। भारतस्य गरिमा अत्र वेदशास्त्र अस्ति। भारतस्य गरिमा रामायण महाभारत अस्ति। भारतस्य गरिमा गीता पुराण अस्ति। भारतस्य गरिमा कला चिकित्सा राजनीति अर्थशास्त्र नीतिशास्त्रे महतः योगदानम् अस्ति। भारतस्य गरिमा वृद्धजनानाम् आशीर्वादे, भारतस्य गरिमा नृपस्य दाने, रङ्गस्य परोपकारे, भारतस्य गरिमा मातृभूमि बलिदाने, कुटुम्बस्य स्नेहे अस्ति। अतः भारतस्य गरिमा सर्वोच्च अस्ति। अस्माकं भारतस्य गरिमा यत् भारतस्य संस्कृति, वयं नूनं सर्वे भारतस्य गरिमा यत् भारतस्य संस्कृति, वयं नूनं रक्षतु। धन्यवादः। अधुना अहं सिमरन खरे 9वीं कक्षायाः अकारयामि। सुप्रभात। मम नाम सिमरन खरे अस्ति। अहं 9वीं कक्षायां जी वर्गे दिल्ली पब्लिक स्कूल भोपालनगरे पठामि। मम विषयः अस्माकं भारतदेशः अस्ति। अस्माकं देशः भारतवर्षः। भारतः एशिया महाद्वीपस्य दक्षिणे स्थितः अस्ति। अत्र शताधिकः कोटिः जनाः वसन्ति। भारतः अतिविशालः अस्ति। भारतस्य उत्तरे हिमालयः अस्ति। भारतस्य दक्षिणे सिन्धुमहासागरः अस्ति। लक्षद्वीप अंडमान निकोबार च भारतस्य द्वीपाः सन्ति। भारतस्य राजधानी दिल्लीनगरम् अस्ति। मुम्बै कलकत्ता चेन्नै हैदराबाद बेङ्गलोर च भारतस्य महत्वपूर्णानि नगराणि सन्ति। अस्माकं राष्ट्रध्वजं त्रीणि वर्णैः युक्तः। उपरि भागे केसररङ्गः, मध्यभागे श्वेतः, अधोभागे च हरितः। ज्ञान विज्ञान साहित्य संस्कृतीनाम् अपूर्वः सङ्गमस्थलः अस्माकं भारतदेशः। अस्माकं भारतदेशः अनेक महापुरुषाणां मातृभूमिः। अशोक, महात्मा बुद्ध, महात्मा गांधी, रानी लक्ष्मीबाई, स्वामी विवेकानंद, स्वामी दयानंद आदि भारतः सर्वे खेले निपुणाः अस्ति। मह्यं स्वदेशे गर्वः अस्ति। सत्यमिदं भूमिकरे
अग्रवाल नवमी कक्षायाः अकारयामि। नमस्कार, मम नाम उदय अस्ति। अहं नवमी कक्षायाम् एच वर्गे दिल्ली पब्लिक स्कूल विद्यालय भोपाल नगरे पठामि। मम विषयः मा खलु वैरं परस्परम्। मित्राणि, अस्मिन् प्रकृतौ सर्वेषां महत्त्वम् अस्ति, न किञ्चित् अत्र व्यर्थः। सर्वेभ्यः ईश्वरस्य कृपा प्राप्यते, सर्वेभ्यः सूर्यस्य प्रकाशः प्राप्यते। पृथ्वी सर्वेषां भारं वहति। यदि एतेषु क्वचित् नियम पाल्यते, विभिन्नता नास्ति, तर्हि किमर्थं वैरम्? अधुना परिवारे पारस्परिक स्नेहस्य महत् भावः दृश्यते। यदि एकस्मिन् परिवारे कलहः चेत् समाजे एकता, समरसता, सामञ्जस्यता कथं भविष्यति? वयं लोभकारणात् ईर्ष्या कुर्मः, तेन मनसि प्रतिस्पर्धा आयाति। तस्याः पूर्णौ वयं अनुशासनं विहाय आचरामः, तस्याः प्राप्तिश्चेत् इतोऽपि मिलेत् इति भावना वर्तते। यस्य कारणात् हानिः जायते तस्मै क्रुध्यामः। क्रोधस्य शान्तेः अभावात् वैरभावना उद्भवति। वयं तस्य अहितं चिन्तयन् व्यवहारः। अस्माकं प्रकृति, जल, वायु, अग्नि आदयः सर्वे विरुद्ध स्वभावशीलाः, परमपि परस्परं तेषां सामञ्जस्यं दृश्यते। यजुर्वेदे उक्तमस्ति, यदि वयं स्नेहं वितरामः, तेन स्नेहम् एव प्राप्स्यामः, अन्यथा वैरेण मनसि बुद्धौ वा सर्वदा ग्लानि दुःखं वा जायते। अतः हे बन्धु, अस्माभिः परस्परं स्नेहे भवितव्यम्। सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विषादः इति उक्त्वा अहं विरामामि। जयतु भारत, जीवतु भारत। अधुना अहम् ईशान भटनागर नवमी श्रेण्यां भवन्तं समक्षम् आगत्य स्वविचारं प्राकटयति। मम नाम ईशान भटनागर। अहं नवमी कक्षायां एच वर्गे DPS विद्यालय भोपाल नगरे पठामि। मम विषयः भ्रष्टाचारस्य प्रभावः। अधुना चतुर्दिक्षु श्रूयमानः अयं शब्दः सर्वत्रैव अस्य दुष्प्रभावः प्राप्यते। भ्रष्टाचारेण तु मानवस्य मस्तिष्कस्य, चरित्रस्य, स्वभावस्य, धर्मस्य च सर्वेषां विकृतिः जायते। सम्प्रति अस्माकं देशे नितरां वर्धमानः अयम्। अधुना शिक्षा जगति, कार्यालयेषु सर्वत्रैव भ्रष्टाचारी जनः दूषणं करोति। अस्य कारणपक्षे अस्माकं मनसि अधिकाधिक लोभस्य भावना अस्ति। अपि च लोभः पापस्य कारणं। भारतस्य प्राचीना संस्कृतिः दानशीला, सन्तोषप्रधाना, स्वकर्मनिरतशीला, मानवधर्माचरणशीला आसीत्। तेषां स्थाने अधिकाधिक धन संग्रहस्य भावना उपस्थिता। अनेन भाषणेन अहं सर्वाणि अपि मित्राणि निवेदयामि, अस्माभिः स्वकर्तव्यानि सम्यक् कुर्याम। तेन एव समाजः स्वस्थः भवेत् इति उक्त्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। अहं शौर्यं जैन नवमी कक्षायाः अकारयामि। मम नाम शौर्यं जैन। अहं नवमी कक्षा एच वर्गे दिल्ली पब्लिक स्कूल भोपाल पठामि। मम विषय अस्माकं देशः। विश्वे पुण्यति पुण्यतमा भूमिः भारत भूमिः, स्वभूमिः आर्यभूमिः, रामकृष्णा भूमिः इत्यादिभिः अलङ्कृता। अयं भारतदेशः सम्पूर्ण विश्वस्य नेत्रेभ्यं कुर्वन् विश्वगुरुरिति उपाधिना विभूषिता आसीत्। अनेकवारं वैदेशिकाभिः आक्रमणापि अस्य संस्कृतिः अक्षुण्णा अस्ति। अनेके महापुरुषाः स्वज्ञानतस्य कौशलादिभिः देशमुन्नीत अलङ्कुर्वन्। अयं देशः संस्काराणां जनकः अस्ति। मातृदेवो भव, पितृदेवो भव, अतिथिदेवो भव इत्यादि आचरणं मानवे भगवद्दर्शनमस्य एव अलौकिकम् अद्भुतं संस्कृतम्।
भारतस्य संस्कृति त्याग प्रधान अस्ति। यदा सर्वे देशाः भोग विलास आदि क्षेत्रे प्रयत्नमानः आसन् तस्मात् पूर्वमेव अत्रात्य महर्षयः त्याग प्रधान आदिक सर्वोष्ट विचारौ अब्रवीत् आसन्। सा विद्या स विमुक्तये इति वाक्ये वयं ज्ञानार्जन कुर्मः। सत्यमेव जयते इत्यनेन सत्यपालन कुर्मः। देशेषु भारतं रम्यं तत्र रम्या च संस्कृति। देशेषु भारतं रम्यं तत्र रम्या च संस्कृति। त्यागदानात् पश्यन्ति धन्यो भारत देशः। त्यागदानात् तपस्य शांति धन्यो भारत देशः। भकारो भक्ति संपन्नो भकारो ज्ञानवाचका तस्मन्नता यशज धन्यो भारत देश जा। धन्यो भारत देश जा। अंत में मैं जयतु संस्कृतम जयतु भारतम। धन्यवाद। अधुना अहम् ऐश्वर्या चौहान नवमी कक्षायाः कारयामि। मम नाम ऐश्वर्या चौहान। अहं नवमी कक्षायाः एच् वर्गे दिल्ली पब्लिक स्कूल भोपाल नगरे पठामि। मम विषयः संस्कृतभाषायाः महत्त्वम्। मित्राणि, नास्ति कश्चित् अत्र सन्देहः यत् देववाणी संस्कृतभाषा सर्वासां भाषाणां जननी अस्ति। देवसंस्कृते आरभ्य अधुना अपि निरन्तरं प्रवहमाना इयं मानवसंस्कृते उत्कृष्टरूपं प्रदर्शयति। अद्य वयं यत् किमपि प्राप्नुमः तत्सर्वम् अस्य कारणादेव, यतोहि मानवेतिहासस्य समग्रं विस्तृतं सुविशालं परिष्कृतं सर्वोत्कृष्टम् आदर्शपूर्णं दर्शनम् अवैत्र भवति। अद्य सम्पूर्णम् अपि विश्वम् अस्य महत्त्वं स्वीकुर्वन्ति, यतोहि यद्यस्य स्वरूपं पश्यामः चेत् गणिते, विज्ञाने, इतिहासे, भाषाक्षेत्रे, अध्यात्मने, दर्शने, संस्कारे, संस्कृतौ, सामाजिक व्यवस्थासु अस्या भाषायाः सम्पन्नता दृश्यते। भास्कर, आर्यभट्ट, कालिदास आदि संस्कृत विद्वांसः अस्या भाषायाः गौरवः सन्ति। रामायण, महाभारत, साहित्य, व्याकरण अस्या प्रत्यक्ष प्रमाणानि सन्ति। अस्य भाषायाः सदृशं कस्याः अपि भाषायाः व्याकरणं नैव प्राप्यते। पाणिनिकृतं व्याकरणं सूक्ष्मातिसूक्ष्मं विस्तराति विस्तृतम् अस्ति। तत्र वर्णितानि सूत्राणि अद्यापि मानवमस्तिष्कं चमत्कुर्वन्ति। भगवद्गीता संसारस्य सर्वाष्वपि भाषासु अनुदिता अस्ति। भारतस्य गौरवं प्राणा संस्कृते एव सन्ति। अतः अस्माभिः सर्वैरपि संस्कृतं पठनीयं, लेखनीयं, व्यवहारकर्तव्यं च। वदतु संस्कृतं, जयतु भारतम्। धन्यवादः।